पिशाच्याः कारितः विवाहः। सुशीला रङ्गनाथस्य एकमात्रा पुत्री। बाल्ये एव तदीया माता दिवङ्गता आसीत्। अतः पितरि अत्यधिका प्रीतिः आसीत् तस्याः। पिता रङ्गनाथः अपि पुत्रीं महता वात्सल्येन पश्यति स्म। यद्यपि तयोः नित्यजीवनं निश्चितं निरातङ्कं च आसीत्, तथापि अल्पेन धनेन विवाहं कथं निर्वर्तयिष्यामि इति महती चिन्ता आसीत् एव रङ्गनाथस्य। अथ कदाचित् प्रातःकाले रङ्गनाथः कार्यार्थं गच्छन् आसीत्। तस्मिन् समये एव गृहस्य स्वामी तम् आहूय, पश्यतु, एतस्मात् मासात् गृहस्य भाटकरूपेण 25 रूप्यकाणि अधिकतया दातव्यानि भवता, अन्यथा एतद् गृहं परित्यक्तव्यम् इति उक्तवान्। गृहस्वामिनः वचनं श्रुत्वा भीतं पितरं दृष्ट्वा तत्रैव स्थिता सुशीला, एतत्तु जीर्णं गृहम् अस्ति। 6 मासेभ्यः पूर्वं गृहस्वामी भाटकम् अधिकीकृतवान् आसीत्। इदानीं पुनः किमर्थम् अधिकं दातव्यम् इति कोपेन उक्तवती। तस्याः वचनात् कुपितः गृहस्वामी, एतावत् सुन्दरं गृहं भवती जीर्णं गृहम् इति वदति खलु? भवतां कृते एतस्य मार्गस्य अन्ते विद्यमानं पिशाचगृहम् एव योग्यम्। किं चर्चया? सायंकालात् पूर्वं सर्वाणि वस्तूनि इतः निष्कासनीयानि, अन्यथा सर्वाणि वस्तूनि बहिः क्षिपामि इत्युक्त्वा गृहस्य अन्तः गतवान्। रङ्गनाथः निस्सहायकतया पुत्रीम् उद्दिश्य, वत्से, मम इदानीं समयः नास्ति, सायंकाले पश्याम तावत्। तत्समये तस्य कोपः किञ्चित् न्यूनः भवेत् इति उक्त्वा ततः निर्गतवान्। सुशीला अन्तः गत्वा पिशाचगृहस्य विषये चिन्तनं कृतवती उपविष्टवती। तस्य एव मार्गस्य अन्ते तत् पिशाचगृहम् आसीत्। गृहस्य स्वामिनी शारदा। जीवितकाले सा बहु उत्तमा आसीत्। सर्वे तां नमस्कुर्वन्ति स्म। अम्बा, मम कष्टम् अस्ति इति कोऽपि आगत्य यदि वदति तर्हि सा तं रिक्तहस्ततया कदापि न प्रतिप्रेषयति स्म। तादृशी शारदा मासत्रयात् पूर्वं केनचित् कारणेन मृतवती। तस्याः पतिः पूर्वमेव दिवङ्गतः आसीत्। तस्मिन् गृहे तस्याः पुत्रः एकः एव अवशिष्टः आसीत्। शारदायाः मरणस्य अनन्तरं तस्मिन् गृहे तस्याः पुत्रः जयदेवः, पाचकः, कर्मकराः च वसन्ति स्म। गच्छता कालेन सर्वे कर्मकराः शारदा पिशाची जाता अस्ति इति, सा रात्रौ गृहे अटन्ती भवति इति वदन्तः कार्यं त्यक्त्वा गतवन्तः आसन्। एतत् सर्वं श्रुत्वा सुशीला, करुणा दया च यत्र नास्ति तत्र वासकरणेन किं प्रयोजनम्? एतदपेक्षया धैर्येण पिशाचगृहे वासकरणम् एव वरम् इति निश्चित्य ततः उत्थाय गृहस्य द्वारं कीलयित्वा बहिः प्रस्थितवती। सुशीला ततः साक्षात् शारदायाः गृहं गतवती। यदा सा गृहस्य समीपं गतवती तावती काले एकः युवकः द्वारं कीलयन् आसीत्। एषः एव जयदेवः स्यात् इति विचिन्त्य सा तं नमस्कृत्य स्वपरिचयम् उक्त्वा आत्मनः परिस्थितिं संक्षेपेण निवेद्य, भवान् कानिचन दिनानि अत्र आश्रयं ददातु कृपया। पिशाचेभ्यः अस्माकं भीतिः तु नास्ति। यदि भवता आश्रयः दीयते तर्हि भवदीयं साहाय्यम् आजीवनं स्मरिष्यामः इति उक्तवती। जयदेवः तस्याः कथनं श्रुत्वा प्रसन्नतया
भवन्तः अस्मिन् गृहे यावत् कालम् इच्छन्ति तावत् कालं तिष्ठन्तु। एतद् गृहं स्वगृहं भावयन्तु भवन्तः। एतद् गृहं पिशाचगृहं न। मम माता पिशाची न अभवत् इति जनाः ज्ञातुं शक्ताः भवन्ति चेत् पर्याप्तम्। इति उक्त्वा गृहस्य कुञ्चिकां तस्यै दत्त्वा कार्यालयं गत्वा सायङ्काले आगमिष्यामि इति उक्त्वा ततः निर्गतवान्। तस्य गमनानन्तरं सुशीला एकवारं गृहम् अवलोक्य जलम् आनीय सर्वं स्वच्छीकृत्य द्वारं पिधाय पूर्वतनगृहम् आगतवती। परिचितस्य सोमनाथस्य भाटकशकटे सर्वाणि वस्तूनि आरोप्य शारदायाः गृहं प्रति आगतवती। तस्मिन् समये एव गृहम् आगतः रङ्गराजः पुत्र्याः कार्यं ज्ञातवान्। ततः सः शारदायाः गृहम् आगतवान्। द्वारम् उद्घाट्य सुशीला पितुः मुखे कोपं दृष्ट्वा, ताता, भवन्तम् अपृष्ट्वा गृहस्य परिवर्तनं कृतवती इति कोपं मा करोतु। गृहस्वामी किम् उक्तवान् अस्ति इति स्मरति खलु भवान्? तावतः अपमानस्य अनन्तरम् अपि तत्र वासं कर्तुं कथं शक्यते? भवान् पिशाचेभ्यः भयं न अनुभवतु। योग्यतानुगुणम् अन्यत् गृहं लब्धं चेत् एतद् गृहं त्यक्त्वा गच्छाम इति उक्तवती। रात्रौ जयदेवः पिता पुत्रीभ्यां सह सन्तोषेण भोजनं कुर्वन् सुशीलया कृतं पाकं बहु इष्टवान्। प्रातः रङ्गनाथः कार्यार्थं गमनसमये शीघ्रम् एव भाटकगृहस्य अन्वेषणं करोमि। रात्रिः भवति चेत् भीतिः मास्तु इति सुशीलाम् उक्त्वा गतवान्। तद्दिने सुशीला गृहं परितः विद्यमानं विशालम् अङ्गणं स्वच्छीकृतवती, कालं यापितवती। यदा रात्रिः अभवत् तदा अन्तः गत्वा पाकम् आरब्धवती सा। पाकसमाप्तितः पूर्वं भवत्या सह सम्भाषणेन विना इतोपि अधिककालं स्थातुं मया न शक्यते इति कश्चित् ध्वनिः आगतः। सुशीला तं ध्वनिं श्रुत्वा परिवृत्य दृष्टवती। तत्रैव विद्यमानेन पीठे काचित् पिशाची उपविष्टवती आसीत्। एषा शारदा एव स्यात् इति मत्वा सुशीला हसन्ती, अम्ब, अहम् अज्ञानेन पृच्छामि। जीवितकाले भवत्या बहूनां जनानां साहाय्यं कृतम् आसीत्, परन्तु भवती मरणानन्तरं कथं पिशाची अभवत्? तस्य परिणामतः अस्मिन् विशाले गृहे भवत्याः पुत्रः एकः एव निवासं कुर्वन् अस्ति इति उक्तवती। तदा पिशाची खेदेन जयदेवस्य विवाहः करणीयः इति मया चिन्तितम् आसीत्, परन्तु सः विवाहे अनासक्तिं प्रदर्शयन् सा मास्तु एषा मास्तु इति वदन् कालं यापितवान्। तावती काले मम आयुः अपि समाप्तम्। तस्य विवाहः न अभवत्। तया इच्छया एव अहं मरणानन्तरं पिशाची अभवम्। वाटिकायां कूपस्य पार्श्वे स्थिते वृक्षे इदानीं मम वासः। प्रतिदिनम् अर्धरात्रे गृहस्य अन्तः गत्वा पुत्रं दृष्ट्वा तृप्त्या गच्छामि स्म। सर्वेषां कार्यम् अपि परिशीलयामि स्म। गच्छता कालेन कर्मकरेषु परिवर्तनं जातम्। अथ कदाचित् मम पुत्रः ज्वरपीडितः सन् मञ्चे शयनं कृतवान् आसीत्। तदा सर्वे कर्मकराः पाचकः च मिलित्वा रात्रौ धान्यं सर्वं चोरयितुम् उद्युक्ताः अभवन्। तस्मिन् क्षणे एव अहं तेषाम् उपरि आक्रमणं कृत्वा, वराकाः, अहं भवतां स्वामिनी शारदा अस्मि। भवतः सर्वान् पुत्रवत् पालितवती आसम्। इदानीं कः एषः विश्वासद्रोहः भवताम्? इतः परम् एवं चौर्यं क्रियते चेत् प्राणैः वियोगः प्राप्तव्यः भवेत् इति भायितवती।
तदा सर्वे भीत्या पिशाची इति आक्रन्दनं कुर्वन्तः पलायितवन्तः। अत्र मम कः वा दोषः इति पृष्टवती। सुशीला यावत् किमपि वक्तुम् उद्युक्ता तावता द्वारताडनशब्दः श्रुतः। शारदा वातायनम् अतिक्रम्य ततः अदृश्या जाता। अथ कदाचित् रङ्गनाथः सन्तोषेण गृहम् आगत्य एकं भाटकगृहं लब्धम् अस्ति। श्वः प्रातःकाले एव इतः प्रस्थानं करिष्यामः इति सुशीलाम् उक्तवान्। रङ्गनाथस्य वचनं श्रुतवतः जयदेवस्य निराशा अभवत्। तथापि पिशाचगृहम् इति प्रसिद्धे अस्मिन् इतोपि अधिककालं वासं कुर्वन्तु इति अहं कथं वदेयम् इति चिन्तयन् सः मौनं स्थितवान्। रङ्गनाथः स्नानं कर्तुं कूपस्य समीपं गतवान्। तस्मिन् एव क्षणे वृक्षात् अवतीर्य शारदा रङ्गनाथस्य पुरतः प्रत्यक्षा जाता। तां दृष्ट्वा रङ्गनाथः कम्पमानः सन् भूमौ भयेन उपविष्टवान्। पिशाची अपि तस्य पुरतः उपविश्य, हे भ्रातः, भवतः भयं मास्तु, मया उक्तं किञ्चित् शृणोतु इत्युक्त्वा स्वस्य समग्रकथां निवेद्य पुनः उक्तवती। श्वः अन्यत् गृहं गच्छाम इति भवतः वाक्यम् अहं श्रुतवती, परन्तु भवतोः सहवासेन मम पुत्रः सन्तोषेण आसीत्। भवतः पुत्रीं तस्मै दत्त्वा विवाहं कृत्वा मम सन्तोषं शाश्वतीकरोतु। तयोः विवाहं दृष्ट्वा अहम् इतः निर्गमिष्यामि इति उक्तवती। तदा दयामयहृदयः रङ्गनाथः, भवत्याः उपकारं कदापि न विस्मरामि। भवत्याः वाक्यम् अतिक्रम्य गन्तुम् अहं सर्वथा न शक्नोमि इति उक्तवान्। रङ्गनाथस्य वाक्यं श्रुत्वा पिशाची, विवाहभोजनं कृतवती इव सन्तुष्टास्मि इत्युक्त्वा वायुना सह गतवती। स्नानम् अपि विस्मृत्य रङ्गनाथः गृहस्य अन्तः आगत्य निराशया उपविष्टवन्तं जयदेवं दृष्ट्वा, वत्स, अस्माकं गमनं भवतः इष्टाय न अभवत् इति भवतः दर्शनात् एव अहं ज्ञातुं शक्नोमि। मम पुत्रीं भवते दत्त्वा विवाहं निर्वर्त्य अहं मम मार्गम् अन्विष्य गमिष्यामि इति हसन् उक्तवान्। तच्छ्रुत्वा जयदेवः रङ्गनाथस्य हस्तौ प्रीत्या दृढतया गृहीत्वा, अहो, परमसौभाग्यं मम! यदि सुशीला मम पत्नी भविष्यति तर्हि एतत् गृहं तस्याः एव खलु भविष्यति। पुत्र्याः गृहं त्यक्त्वा भवान् एकः एव कुत्र गच्छेत्? त्रयः अपि मिलित्वा वासं करवाम इति सन्तोषेण उक्तवान्। तत्रैव स्थित्वा तयोः सम्भाषणं श्रुतवती सुशीला लज्जया शिरः अवनमय्य पार्श्वप्रकोष्ठं प्रविष्टवती। कथा समाप्ता।